गणपतये त्वमेव प्रत्यक्षं दत्तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हृदं वच्मि सत्यं वच्मि ब्रह्मा अवताराम् अवसोताराम् अवदाताराम् अवधाताराम् अवानुदानमवशिष्याम् अवपश्चात् प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तिष्ठ्यते सर्वं जगदिदं त्वयलयमेष्यते सर्वं जगदिदं त्वय प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थानत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यः त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यः त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादीर्घोर्मुच्चार्य वर्णादीर्घनिरन्तरम् अनुस्वारः परतरः अर्धेन्दुरसुताम् कालेन रुद्राम् वेदत्वमनुस्वरूपाम् प्रकारं पूर्वरूपाम् अकारो मध्यमरूपाम् अनुस्वारश्चान्तरूपाम् इन्दुरुत्तररूपाम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकर्षिः निश्चलगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो धन्वन्तरि प्रचोदयात् एकदन्तं चतुर्हस्तं भासमङ्कुशधारिणं वरदं च वरदं हस्ते बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासुजं रक्तगन्धानुलिप्तां रक्तपुष्पेण सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमुच्यताम् आविर्भूतं च शिष्यादौ भजते पुरुषात्परम् एवं ध्यायति यो नित्यां स योगी योगिनामरः नमो राजपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये